ये देता एव देवता प्रीणाति पर्याप्त्यानन्दरायाय सर्वस्तोमोतिरात्र उत्तममहद्भवति सर्वस्याप्यै सर्वसिद्ध्यै सर्वमेव देवाप्नोति सर्वं जयते शतञ्जीव शरदो वर्धमान इत्यभिनिगमो भवति शतमिति शतं दीर्घमायुर्मरुत एनावर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः आयुर्दाट्टे हविषोजुषानो घृतप्रतीको घृतयोनिनेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षतादिमम् पश्यति पुत्रम् पश्यति पौत्रम् प्रजया पशुभिर्मिथुनैर्जायते यस्यैवं विदुषोऽग्निहोत्रं जुह्वति यवतेन देवं वेद लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी भूत समस्तदेव वरिताम् लोकैकदीपाङ्कुरा श्रीमन्मन्दकटाक्षलब्धविभवत् ब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा शतमानम् भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति सर्वस्याप्यै सर्वसिजित्यै सर्वमे